जगतोऽस्य वेङ्कटपतेर्विष्णोः परं प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तच्छान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातराम्। सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायणध्यानाः सावधानाः। श्रीमन्कृपाजलनिधे कृतसर्पलोकसर्पघ्नशक्तनतवत्सलसर्पशेषिन् स्वामिन् सुशेलसुलभाश्रितपारिजात श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायणध्यानाः सावधानाः। आलोपुरार्पितसुजात सुगन्धिपुष्पसौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायणध्यानाः सावधानाः। सत्यो विकासि समुदित्वरसान्द्ररागसौरभ्य निर्भरसरोरुह साम्यवार्ताम् सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायणध्यानाः सावधानाः। रेखामयध्वज सुधाकलशातपत्रवज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृतधरौ परतत्त्वचिह्नैः श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायणध्यानाः सावधानाः। भीतिकमलाकर पल्लवाभ्यां संवाहनेऽपि सपदिक्लममादधानो कान्तामवाङ्मनसगोचर सौकुमार्यौ श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये। सावधानाः सुमुहूर्ताः सावधानाः श्रीलक्ष्मीनारायणध्यानाः सावधानाः। पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ